नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्म। अद्य वयं भारतीय वैज्ञानिकाः इत्यस्य विषयस्य द्वितीयभागस्य विषये आलोचनां कुर्मः। द्वितीयभागस्य वैज्ञानिकस्य नाम भवति अश्विनीकुमारौ इति। तर्हि आयान्तु विषयारम्भं कुर्मः। अस्माकं देशे वैदिककाले चिकित्साक्षेत्रे बहून्नतिरभूत्। वैदिककाले भारते द्वौ महान्तौ चिकित्सावैज्ञानिकौ आस्ताम्। तयोर्नाम अश्विनीकुमाराविति। तौ द्वौ यमजौ भ्रातरौ आस्ताम्। तथा च सर्वदा मिलित्वा तौ द्वौ अतिष्ठतामितीदं वर्णनमुपलभ्यते यत् तौ द्वौ देवानां चिकित्सामकुरुताम्। अपि च संसारे विद्यमानानां लोकानां चिकित्सामप्यकुरुताम्। समये समये जनाः कथं निरोगिणः भवेयुः तदर्थमुपायमप्यवदताम्। रोगदोष रोगनिवारकयोः द्वयोः अश्विनीकुमारयोः विषये ऋग्वेदे एकस्याः वैदिक्याः कथायाः प्रसंगे इत्थं वर्णितमस्ति यद्देवानां गुरुः बृहस्पतिः भवति। तस्य एक एव पुत्रः आसीत्। तस्य नाम समयूः। स एकदा रोगेण पीडितः जातः। बहूपचारे कृते सति रोगस्योपशमनं नाभवत्। तदनु बृहस्पतिः समयोः रोगोपशमनाय अश्विनीकुमारौ आगन्तुम् अप्रार्थयत्। तत्पश्चात् अश्विनीकुमारौ समागत्य चिकित्साम् अकुरुताम्। तदनु तस्य समयोः रोगाः दूरङ्गताः। तस्मादेव दिनात् बृहस्पतिः तौ द्वौ औषधिष्वामी इत्याजुहाव। तथा बहुप्रशंसाम् अपि अकरोत्। पुराणेष्वपि तयोः द्वयोः अश्विनीकुमारयोः महिमा विस्तृतरूपेण वर्णितः अस्ति यत् धन्वन्तरि देवराजभरद्वाजाभ्याम् आयुर्वेदस्य ज्ञानमवाप्तवान्। पुराणस्य क्रमानुसारं ब्रह्मा दक्षप्रजापतिः अश्विनीकुमारौ इन्द्रम् इन्द्रभरद्वाजम् आयुर्वेदस्य शिक्षामददात् इति। अतः साक्षादेव एवं वक्तुं शक्यते यत् इन्द्रतः साक्षादेव धन्वन्तरी आयुर्वेदस्य ज्ञानमाप। यद्यपि इन्द्रप्रजापत्योः सर्वेषां लोकानां ज्ञानस्य स्वामिनौ भवतः तौ द्वौ इंद्र प्रजापत्यौ केवलं
स्वाधीनस्थं कारयितुम् अवाञ्छतां तथा च पदवी अपि तादृशी आसीत् परन्तु यद्यपि पुंखानुपुंखरूपेण विचार्यते तर्हि आयुर्वेदस्य श्रेयः केवलम् अश्विनीकुमारयोः कृते ध्येयं भवति। अतः चिकित्साशास्त्रमिदं यमलभ्रातरौ अश्विनीकुमारौ विना सार्थकमसम्भवं च अभविष्यत्। औषधिज्ञानकारणादेव अश्विनीकुमारौ सर्वेषां यूनां सदृशं स्वस्थसुन्दरं च आस्ताम्। अश्विनीकुमारौ वृक्षकन्दमूलादेव आयुर्वैदिकौषधं निर्माय वृद्धर्षिच्यवनाय अदात् येन च्यवनर्षिः पुनः युवावस्थाम् आप। तदौषधं च्यवनप्राशनाम्ना प्रसिद्ध्यति। न केवलम् औषधविज्ञाने एतौ द्वौ प्रसिद्धिम् आपतुः अपितु शल्यचिकित्सायां तौ द्वौ प्रवीणौ आस्ताम्। तयोः शल्यचिकित्साज्ञानस्योदाहरणमित्थं भवति यत् यागे कर्तितानामश्वानां मस्तकस्य पुनः संयोजनं पुषाद्वारा दन्तः त्रुटनात् परं पुनः नूतनदन्तानां स्थापनं कर्तितस्य हस्तस्य स्थाने पुनः नूतनहस्तस्य स्थापनमित्यादयः भवन्ति। अश्विनीकुमारौ देवराजं प्रति आयुर्वेदस्य शिक्षां दापयामासतुः रोगमुक्ताः भवितुं रहस्यम् अपि अवदतां तथा च शरीरे वातपित्तकफादीनां त्रयाणां रोगाणां कारणविषये सूचयामासतुः। स्वास्थ्यसंयमसदाचाराणां मार्गं तौ द्वौ प्रादर्शयताम् येन मार्गेण वर्तित्वा अस्माकं ऋषिमुनिरामकृष्ण भीष्मादयः दीर्घजीवनम् आपन्। तेनैव कारणात् प्राचीनभारतस्य समाजः सुस्थदीर्घजीवी च अभवत्। जनाः जीवेमः शरदः शतं यावदजीवन्। अद्य एतावत्पर्यन्तं द्वितीयभागस्य विषये वयम् आलोचनां कृतवन्तः। श्वः तृतीयभागस्य विषये आलोचनां करिष्यामः। अतः सर्वेभ्यः धन्यवादाः। नमो नमः।